स्थापयामि। ओम भूर्भुवस्सुः अत्राय नमः अत्रिम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः अवधत्ताय नमः अवधत्तिम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः ऐन्द्राय नमः ऐन्द्रिम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः कौमार्याय नमः कौमारीम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः ब्रह्मणे नमः ब्राह्मीम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः वाराहे नमः वाराहीम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः चामुण्डाय नमः चामुण्डम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः वैष्णवे नमः वैष्णवीम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः माहेश्वराय नमः माहेश्वरीम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः विनायकाय नमः विनायकीम् आवाहयामि स्थापयामि। ओम भूर्भुवस्सुः प्रतिष्ठा सर्वदेवानां मित्रा वरुणदेवीनां प्रतिष्ठाते करोम्यत्र मण्डले देवते सह ब्रह्माद् आदिदेवताः देव्याः सुप्रतिष्ठा वरदा भवतः।